ॐ श्री यमामाय नमः चन्दनं समर्पयामि। ॐ श्री यमामाय नमः चन्दनं समर्पयामि। ॐ श्री यमामाय नमः सुखदेवाय नमः चन्दनं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं समर्पयामि। ॐ श्रीं श्रीयमामाय नमः हल्दीं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं कुङ्कुमक्षतं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं समर्पयामि। ॐ श्री यमामाय नमः हल्दीं समर्पयामि। ॐ श्री यमामाय नमः चन्दनं समर्पयामि। ॐ श्री यमामाय नमः कुङ्कुमं समर्पयामि। ॐ श्री यमामाय नमः कुङ्कुमं समर्पयामि। ॐ श्री यमामाय नमः अक्षितं समर्पयामि। ॐ श्री यमामाय नमः कुङ्कुमं समर्पयामि। ॐ श्री यमामाय नमः अक्षितं समर्पयामि। ॐ श्री यमामाय नमः अक्षितं समर्पयामि। ॐ श्री यमामाय नमः अक्षितं समर्पयामि।